सर्वेषां स्वागतम्। वयं तैत्तिरीय उपनिषदि आनन्दवल्ली इति द्वितीयविभागे पञ्च अनुवाकान् पठितवन्तः, अधीतवन्तः, परिशीलितवन्तः। अग्रे षष्ठः अनुवाकः इति तत्र विषयः कः इति ज्ञातुं प्रयत्नं कुर्मः। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। वन्दे शुकतातं तपोनिधिम्। अस्तु, षष्ठ मन्त्रस्य एकवारं पठनं करोमि। असन्नेव स भवति असत् ब्रह्मेति वेद चेत्, अस्ति ब्रह्मेति चेत् वेद सन्तमेनं ततो विदुरिति। तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो अनुप्रश्नाः उत अविद्यानाम् अमुं लोकं प्रेत्य कश्चन गच्छति। आहो विद्यानममुं लोकं प्रेत्य कश्चित् समश्नुता। सो अकामयत बहुस्यां प्रजायेति। स तपोतप्यत स तपस्तप्त्वा इदं सर्वम् असृजत। यदिदं किंच तत्सृष्ट्वा तदेवानुप्राविशत्। तदनुप्रविश्य सच्चतेच्छाभवत्। निरुक्तं च अनुरुक्तं च निलयनं च अनिलयनं च विज्ञानं च अविज्ञानं च सत्यं च अनृतं च सत्यमभवत्। यदिदं किंच तत्सत्यमिति आचक्षते तदप्येष श्लोको भवति इति षष्ठः अनुवाकः। विषयः वस्तुतः उत्तमः अस्ति, सामान्यः एव। एतावता वयं यत् पठितवन्तः तदाधारेण प्रश्नः अपि भवति। भगवतः विचारः कः इति अपि अस्मिन् अनुवाके वदन्नस्ति। इत्युक्ते असन् एव सः इत्युक्ते ब्रह्म असत् इति इत्युक्ते नास्ति इति केचन चिन्तयन्ति। ओके, न ब्रह्म सत् इति अस्ति इति केचन चिन्तयन्ति। ये असत् इत्युक्ते नास्ति, सत् इत्युक्ते एक्सिस्टेन्स् किल। वस्तुतः ये नास्ति इति चिन्तयन्ति सः पुरुषार्थमेव न प्राप्नोति। पुरुषार्थम् इत्युक्ते जन्मनः सार्थकमेव। यः अस्ति इति जानाति सः ब्रह्मवित् भवति। सः ब्रह्मानं जानाति इति वदति। अस्ति इति चेत् नास्ति इति चिन्तयन्ति चेत् प्रश्नः भवति अत्र। तर्हि प्रेत्या प्रेत्या इति यत्र अस्ति, प्रेत्या इति शब्दस्य अर्थं वयं स्वीकुर्मः मरणं प्राप्य, मरणानन्तरं। यदि ब्रह्म नास्ति असत् इति चिन्तयति सः मरणानन्तरं ब्रह्म प्राप्नोति वा? यः सत् इति चिन्तयति, अस्ति इति वदति, सः प्रेत्य मरणानन्तरं किं प्राप्नोति, कुत्र गच्छति इति प्रश्नः शिष्यः पृच्छति। तर्हि एवं सर्वमपि विचारः खलु, चिन्तनमथनं। तर्हि वस्तुतः भगवतः आशयः कः
इत्युक्ते अस्मिन् अनुवाके वदति भगवान् अपि अमुं लोकम् इत्युक्ते एतं लोकं प्रति आगन्तुम् इच्छति स्म। अतः सः एतस्य लोकस्य सृष्टिं कृतवान्। लोकस्य सृष्टिं कर्तुं तपः कृतवान्। तपः कृत्वा लोकस्य सृष्टिं कृत्वा तस्मिन् प्रवेशं कृतवान्। तर्हि कुत्र अस्ति भगवान्? सर्वत्र अस्ति खलु। यदि सः प्रविष्टवान् इत्युक्ते सर्वत्र भगवान् अस्ति इति यः जानाति सः पश्यति, यः न जानाति अत्र नास्ति इति चिन्तयति। एतदपि भगवतः किमर्थं सः एवम् अत्र प्रविशति इत्यादिषु किञ्चित् अग्रे प्रायः श्री अरविन्दस्य विचारः इति वदन्ति। किन्तु ज्येष्ठाः अपि वदन्ति, किं वदन्ति, किमर्थं सः सृष्टवान्, किमर्थं सः अत्र प्रविष्टवान् इत्युक्ते तत्र औन्नत्यं हयर् लेवेल्स् प्रति मानवजातिम् उन्नेतुमेव अत्र आगतवान्। अतः अत्र एषः लोकः व्यर्थः नास्ति इति एव अस्माभिः ज्ञातव्यम्। एतस्य अनुवाकस्य तात्पर्यं तदेव। एकं तु स्मरन्तु, वयं सर्वदा एतावता तत्र प्रथमं किं पठितवन्तः? अन्नमय खलु, अन्नमय कोशः इति, अन्नमय शरीरम् इति खलु, अनन्तरं प्राणम् इति, अनन्तरं मनः, अनन्तरं विज्ञानम्, अनन्तरम् आनन्दः। सर्वम् अस्मासु एव अस्ति खलु। एकमेकम् यदि प्राप्नुमः तर्हि उन्नत स्तरमुद्दिश्य गच्छामः। किन्तु प्रतिस्तरे यदा अन्नमयस्तरे स्मः तर्हि तत्र अन्नमय पुरुषः, तत्र वयं पठितवन्तः खलु, तस्य वामतः एवम् अस्ति, दक्षिणतः एवम् अस्ति, उपरि एवम् अस्ति, पुच्छः एवम् अस्ति तस्य शरीरस्य इति स्मरन्ति वा? अन्नमय शरीरस्यापि पठितं, प्राणमय शरीरस्यापि पठितं, मनोमय शरीरस्यापि पठितं, ज्ञानमय शरीरं। यदि विज्ञानम् अपि आनन्देन पूर्णं भवति तर्हि आनन्दमय शरीरस्यापि पृष्ठ तत्र दक्षिणपार्श्वः, वामपार्श्वः, उपरि, अधः मानवस्य आनन्दमय शरीरस्य आकारः किं भवति इति अपि वयं गत तत्र अनुवाके पठितवन्तः। इदानीं तदेव किञ्चित् अग्रे गतं। वयं प्रतिमन्त्रस्य यदि परिशीलयामः तदेव प्रचलति। तद् एकं पुनः एकवारम् एतत् विभज्य पठामि, अवगन्तुं प्रयत्नं कुर्मः। असन् एव सः भवति असत् ब्रह्मा इति वेद चेत्, ब्रह्मा असत् इति यदि वेद इत्युक्ते जानाति। अतः भवन्तः सर्वे एतावता उपनिषत् टेक्नालजि, उपनिषत् शब्दानाम् अर्थं ज्ञातवन्तः। अतः पुनः तस्य अर्थं न वदामि, स्मरन्तु। ओके, वेद चेत् इत्युक्ते जानाति चेत् इति एव अर्थः। असत् ब्रह्मा इति वेद चेत् सः तत्र अविद्यालोकं प्राप्नोति इति। अविद्यालोकम् इत्युक्ते किं? पुरुषार्थविहीनः भवति। पुरुषार्थम् इत्युक्ते सार्थकता, जन्म सार्थकता इति। अस्ति ब्रह्मा इति चेत् वेद सन्तं येनं, सन्तम् अस्ति ब्रह्मा इति यः जानाति तर्हि सः प्रथमं सन्तम् इत्युक्ते सत्पुरुषाणां स्थानं खलु, तत्र सन्तम् इत्युक्ते ब्रह्मविदस्थानं प्राप्नोति इति। तर्वात् अनन्तरं विदुहि इति, तस्य एषः एव शरीरः आत्मा पूर्वस्य, वयं पूर्वमेव दृष्टवन्तः खलु,
पूर्वस्य शरीरस्य इति वदति चेत् पूर्वं वयं किं पठितवन्तः आनन्दशरीरस्य विषये पठितवन्तः खलु विज्ञानमय शरीरम् आनन्देन पूर्णम् अभवत् अतः पूर्वस्य इत्युक्ते आनन्दमय शरीरस्य इति अतः अनुप्रश्नाः एतदनुसृत्य प्रश्नः अस्ति उत अविद्वान् अमुं लोकं प्रेत्य कश्चन गच्छति तत्र तत्र अविद्वान् यदि अमुं लोकं प्रेत्य इत्युक्ते एतत् लोकं त्यक्त्वा यदि मरणं प्राप्नोति अहो विद्वान् अमुं लोकं प्रेत्य इति तर्हि एवं विद्वान् कुत्र गच्छति अविद्वान् कुत्र गच्छति इति कश्चित् समश्नुते सः अहो इति इत्युक्ते अकामयत बहुस्याम् अस्तु एतत् प्रश्नः एवं स्थापयतु अकामयत इत्युक्ते अपेक्षितवान् इत्युक्ते इच्छां कृतवान् कामं तत्र कामितवान् कः भगवान् किमिति अकामयत बहुस्यां प्रजायेय इत्युक्ते अहं प्रजानां कृते प्रजा इत्युक्ते वस्तुतः सन्तानम् इत्यपि अर्थः अहमपि अस्मिन् लोके अमुं लोकं प्रविश्य तत्र अहं जन्म प्राप्तुमिच्छामि इति ब्रह्मा चिन्तितवान् अकामयत बहुस्याम् इत्युक्ते तत्र बहु रूपान् अहं धरामि इति प्रजायेय इति सः तपः अतप्येत अहम् एवं लोकं सृष्ट्वा लोके अहं प्रविशामि अहं तत्र जन्म प्राप्तुम् इच्छामि इति सः तदर्थं तपः कृतवान् ब्रह्मापि अतः मानव जन्म अद्भुतम् एषः जन्म यदस्ति व्यर्थः न भवेत् तदर्थम् अस्माभिः वयम् एकः एव प्रश्नः किमर्थम् अत्र आगतवन्तः इति तु सर्वदा चिन्तनीयम् तपः अतप्येत सः तपः तप्त्वा इदं सर्वम् असृजत तपः कृत्वा एतत् सृष्टिं सर्वं सृष्टवान् यत् इदं च किं च तत् सृष्ट्वा तदेव अनुप्राविशत् एतत् तपः कृत्वा एतत् सृष्टिं कृत्वा सृष्टिम् प्राविशत् अनुप्रवेशं कृतवान् इत्युक्ते प्रविष्टवान् अत्र जन्मापि प्राप्तवान् अत्र अस्मिन् सः प्रविष्टवान् तत् अनुप्रविश्य सत् च त्यत् च अभवत् तर्हि अत्र कुत्र अस्ति इत्युक्ते सत् मध्ये अपि अस्ति असत् अपि सः अस्ति तत्र निरुक्तः अस्ति अनिरुक्तः इत्युक्ते व्यक्तीकरणम् यतः यदा दृश्येत अनिरुक्तः न दृश्येत निलयनम् अनिलयनं कुत्रचित् तस्य निलयम् अस्ति कुत्रचित् अनिलयः इत्युक्ते निवासस्थानम् अनिलयः अस्ति विज्ञानम् अविज्ञानं सर्वं सः एव इति सत्यम् अनृतम् ओके सर्वमपि सः एव इदानीं वदतु यदि ब्रह्मा इति सः न जानाति इत्युक्ते किम् असत् मध्ये सः अस्ति असत् अपि ब्रह्म एव स्पष्टम् इत्युक्ते सत् ज्ञातुम् असत् एकं सोपानं ततः अग्रे गन्तव्यं गत्वा ज्ञातव्यम् अतः साध्यं साधनं साधकः ओके वयम् इतः तत्र गन्तुम् एकं वाहनं स्वीकुर्मः वाहनमपि आवश्यकं खलु साधनमेव तत्र प्राप्तिः अपि आवश्यकं वाहनमपि आवश्यकम् अतः वाहनस्य अनुग्रहः अपि आवश्यकम् इत्युक्ते वाहनस्य आधारमपि वयं स्वीकुर्मः एव अतः तत् न केवलं तत्र कार्यालयः इति वा देवालयः एव तदेव अस्ति एतत् नास्ति इति चिन्तयामः चेत् कथम्
अतः सर्वमपि भगवान् एव इति ज्ञानम् आवश्यकम् इति अत्र मन्त्रं वदति। तत् सत्यं यत् इदं किञ्च तत् सत्यम् इति आचक्षते तदपि एष श्लोकः इति षष्ठः अनुवाकः। इत्युक्ते अत्र इतोपि किञ्चित् उक्त्वा अत्र स्थगयामः। एवं प्रविश्य परब्रह्मं समान असमान इति विभागः भवति। तत् कथं समान असमान कथं भवति इत्युक्ते देशकालमान परिस्थितिम् आधारीकृत्य तरः तत्र भवति। इत्युक्ते सर्वस्य आश्रयः निलयः निलयः इत्युक्तं किल। व्यवहारे वस्तुषु सत्यस्वरूपं मूर्तद्रव्यम्। आकाशः इत्युक्ते कः अर्थः जानन्ति वा? वस्तुतः आकाशः इत्युक्ते रिक्तस्थानं, शून्यम्। अतः एतत् तर्कशास्त्रम् इति एकमस्ति अस्माकं लाजिक्। तत्र वदन्ति एकं पात्रम् अस्ति, पात्रे आकाशः अस्ति इति, किमपि नास्ति इति तर्कशास्त्रज्ञाः न वदन्ति। तत्र किमस्ति इत्युक्ते आकाशः अस्ति इति अङ्गीकुर्वन्ति वा? अवगच्छति किल? रिक्तं स्थानम् इत्युक्ते किं? शून्यं। शून्यमस्ति इति। तत्र किम् असत्यं? तत्र स्पष्टं। तत्र रिक्तम् इत्युक्ते किमपि नास्ति इति न, रिक्तम् इति एकमस्ति किल इति। यत् अस्माकं दुर्बलाचार्यैः सह एतादृशमेव विवादः भवति सर्वदा। अस्तु, तदा अत्र अद्य वयं किं विषयं नूतनं ज्ञातवन्तः? भगवान् एतत् सृष्ट्वा अत्र अहं प्रविशामि इति सः कामितवान्, अकामयत। अतः सः सृष्टिं कृत्वा सर्वत्र सः व्याप्तः अस्ति। एतत् ज्ञानं यस्य अस्ति सः एव वस्तुतः विज्ञानी। अतः असत् नास्ति इति उक्तवान् इत्युक्ते किं? नास्ति इति शब्दे एव अस्ति इति अस्ति इत्युक्ते तस्य उद्देशः अत्र नास्ति इति वा तत् नास्ति इति वा, अन्यत् अस्ति खलु, तदेव स्वीकरणीयम्। अतः एतत् अस्मिन् अनुवाके विषयः तत्र अल्पः एव अस्ति, किन्तु किञ्चिदिव गम्भीरः अस्ति। ओके, भगवान् बहुविधा अस्मिन् लोके वसितुम् इच्छति। अतः लोकं सृष्ट्वा सः भिन्न भिन्न प्रदेशेषु, अस्माकं भगवद्गीतायामपि अस्ति, भगवद्गीतायामपि आगतं किल सप्त विश्वरूप संदर्शनं। तत्र 17 अध्यायः अत्र अस्मि तत्र अस्मि इति वस्तुषु एकवारं वदति, अनन्तरं व्यक्तिषु अपि वदति। अतः एतत् केवलं पदविभागम् एकवारं पठित्वा समापयामि। असन्नेव सः भवति असत् ब्रह्मा इति वेद चेत् अस्ति ब्रह्मा इति चेत् वेद सन्तम् एनं ततः विदुः इति तस्य एषः एव शारीरः आत्मा यः पूर्वस्य अथ अतः अनुप्रश्नाः उत अविद्वान् अमिं लोकं प्रेत्य कश्चन गच्छति अहो विद्वान् अमुं लोकं प्रेत्य कः कुत्र गच्छति इति कश्चित् समश्नुते। एवं चिन्तितवान् सः अकामयत, भगवान् एवं कामितवान्। बहुस्याम्, श्याम् इत्युक्ते अहम् इति किल, उत्तमपुरुष एकवचनम्। अहं बहुस्याम्, अहं बहुविध बहुषु अहं भवितुम् इच्छामि इति। प्रजायेय इत्युक्ते प्रजानां कृते। ओके, प्रजा वस्तुतः प्रजा इत्युक्ते अहं जन्म प्राप्तुम् इच्छामि इति अपि अर्थः। ओके, इति सः तपः अतप्येत, सः तपः तप्त्वा इदं सर्वम् असृजत,
यत् इदं किं च तत् सृष्ट्वा तत् एव अनुप्राविशत् तत् अनुप्रविश्य सत् च तत् अच्युत्य प्रवेशानन्तरं कुत्र कुत्र अस्ति सः इति वदति सत् च त्यत् च अभवत् निरुक्तं च अनिरुक्तं च निलयनं च अनिलयनं च विज्ञानं च विज्ञानं च सत्यं च अनृतं च सत्यम् अभवत् इत्युक्ते एतत् सत्यम् अभवत् जातम् इति यत् इदं किञ्च तत् सत्यम् इति आचक्षते एतत् सत्यम् इति यः पश्यति अथवा यः जानाति तत् अपि एषः श्लोकः वदति सः सर्वं जानाति इति तात्पर्यम् स्वस्ति।